మాత్రేనమ అందరికీ నమస్కారం అండి నేను మీ స్వర్ణ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఈరోజు ఈ వీడియోలో శ్రీ మంగళగౌరీదేవి అష్టోత్తర శతనామావళిని ఏ విధంగా పఠించాలో తెలుసుకుందామండి అంతకన్నా ముందు మొదటిసారిగా ఎవరైనా మన ఛానల్ని చూస్తున్నట్లయితే ప్లీజ్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి పక్కన ఉన్న బెల్లైకాన్ని కూడా క్లిక్ చేసుకోండి ఇంకా ఆలస్యం చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాము श्रीमङ्गलगौरीदेवी अष्टोत्तरशतनामावळिप्रारम्भः ॐ गौर्यै नमः ॐ गणेशजनन्यै नमः ॐ गिरिराजतनूद्भवायै नमः ॐ गुहाम्बिकायै नमः ॐ जगन्मात्रे नमः गङ्गाधरकुटुम्बिन्यै नमः ॐ वीरभद्रप्रसुवे नमः ॐ विश्वव्यापिन्यै नमः ॐ विश्वरूपिन्ये नमः ॐ विश्वरू अष्टमूर्त्यात्मिकायै नमः ॐ कष्टदारिद्रसमिन्यै नमः ॐ शिवायै नमः ॐ शम्भव्यै नमः ॐ शाङ्कर्यै नमः ॐ बालायै नमः ॐ भवान्यै नमः ॐ भद्रदायिन्यै नमः ॐ माङ्गल्यदायिन्य नमः ॐ मङ्गलायै नमः ॐ मञ्जुभाषिन्यै नमः ॐ महेश्वर्यै नमः ॐ महामायायै नमः ॐ मन्त्राराध्यायै नमः ॐ महाबलायै नमः ॐ हेमाद्रिजायै नमः ेमवत्यै नमः ॐ पार्वत्यै नमः ॐ पापनासिन्यै नमः ॐ नारायणांशजाय नमः ॐ नित्यायै नमः ॐ निरीशाय नमः ॐ निर्मलायै नमः अम्बिकायै नमः ॐ मृणान्यै नमः ॐ मुनिसंसेव्यायै नमः ॐ मानिन्यै नमः ॐ मेनकात्मजायै नमः ॐ कुमार्यै नमः ॐ कन्यकाय नमः ॐ दुर्गायै नमः ॐ कलिदोषनिषूदिन्यै नमः ॐ कात्यायिन्यै नमः ॐ कृपापूर्णायै नमः ॐ कल्याण नमः ॐ कमलार्चिताय नमः ॐ सत्यै नमः ॐ सर्वमयै नमः ॐ सौभाग्यदायै नमः ॐ सरस्वत्यै नमः ॐ अमलायै नमः ॐ अमरसंसेव्याय नमः ॐ अन्नपूर्णायै नमः ॐ अमृतेश्वर्यै नमः ॐ अखिलागमसंस्तुत्याय नमः सुखसच्चित्सुधारसायै नमः ॐ बाल्याराधितभूतेशाय नमः ॐ भानुकोटिसमद्युतये नमः ॐ हिरण्मय नमः ॐ परायै नमः ॐ सूक्ष्मायै नमः सीतां सुकृतशेखरायै नमः ॐ हरिद्राकुङ्कुमाराध्याय नमः ॐ सर्वकालसुमङ्गल्यै नमः ॐ सर्वभोगप्रदायै नमः ॐ सामसिखायै नमः ॐ वेदान्तलक्षणाय नमः ॐ कर्मब्रह्ममयै नमः ॐ कामकलनायै नमः ॐ काक्षिताद्धदायै नमः ॐ चन्द्रार्कायितताटङ्कायै नमः ॐ चिदम्बरशरीरिण्यै नमः ॐ चक्रवासिन्यै नमः ॐ देव्यै नमः ॐ कामेश्वरपत्न्यै नमः ॐ कमलायै नमः ॐ मातिप्रियाधाङ्गै नमः ॐ मार्केण्डेयवरप्रदायै नमः ॐ पुत्रपौत्रवरप्रदायै नमः ॐ पुण्याय नमः पुरुषार्थप्रदायिन्यै नमः ॐ सत्यधर्मरतायै नमः ॐ सर्वसाक्षिण्यै नमः ॐ शशाङ्करूपिण्यै नमः ॐ श्यामलायै नमः ॐ बगलायै नमः ॐ चण्डायै नमः मातृकायै नमः ॐ भगमालिन्यै नमः ॐ शूलिन्यै नमः ॐ विरजायै नमः ॐ स्वाहाय नमः ॐ स्वधाये नमः ॐ प्रत्यङ्गिराम्बिकाय नमः ॐ आर्यायै नमः ॐ दाक्षायिण्यै नमः ॐ दीक्षायै नमः ॐ सर्ववस्तूत्तमोत्तमायै नमः ॐ शिवाभिधानाय नमः ॐ श्रीविद्यायै नमः ॐ प्रणवाघस्वरूपिण्यै नमः क्रीङ्कार्यै नमः ॐ नादरूपिण्यै नमः ॐ त्रिपुरायै नमः ॐ त्रिगुणायै नमः ॐ ईश्वर्यै नमः ॐ सुन्दर्यै नमः ॐ स्वर्णगौर्यै नमः षोडशाक्षरदेवतायै नमः इति श्रीमङ्गलगौरी अष्टोत्तरशतनामावलिसम्पूर्णम्